ಸ್ಖಲಿತ ಪಾದಾನಾಂ ಭೂಮಿರೇವಾವಲಂಬನಂ ವೈಜಾತಾಪರಾಧನಾಯ ತ್ವಮೇವ ಶರಣಂ ಶಿವೇ ಶಿವಶಕ್ತ್ಯಾಯುಕ್ತೋ ಯದಿ ಭವತಿ ಶಕ್ತಃ ಪ್ರಭವಿತುಂ ನ ಚೇದೇವಂ ದೇವೋ ನ ಖಲು ಕುಶಲಃ ಸ್ಪಂದಿತುಮಪಿ ಅತಸ್ತ್ವಾಂ ಆರಾಧ್ಯಾಂ ಹರಿಹರ ವಿರಿಂಚಾದಿಭಿರಪಿ ಪ್ರಣಂತುಂ ಸ್ತೋತುಂ ವಾ ಕಥಮ ಕೃತ ಪುಣ್ಯಕ ಪ್ರಭವತಿ ತನೀಯಾಂ ಸಂಪಾಂಸುಂ ತವ ಚರಣ ಪಂಕೇರುಹ ಭವಂ ವಿರಿಂಚಿಹಿ ಸಂಚಿನ್ವನ್ನೇ ವಿರಚಯತಿ ಲೋಕಾನ ವಿಕಲಂ ವಕೃತ್ಯೇನಂ ಶೌರಿಹಿ ಕಥಮಪಿ ಸಹಸ್ರೇಣ ಶಿರಸಾಯಾಂ ಹರಃ ಸಂಜೋತ್ಯೈನಂ ಭಜತಿ ಭಸಿತೋ ಧೂಲನ ವಿಧಿಂ ಅವಿದ್ಯಾನಾಂ ಅಂತಸ್ತಿಮಿರಮಿಹಿರ ದ್ವೀಪನಗರೀ ಜಡಾನಾಂ ಚೈತನ್ಯ ಸ್ತಗತ ಮಕರಂದ ಶ್ರುತಿಚರೀ ದರಿದ್ರಾಣಾಂ ಚಿಂತಾಮಣಿಗುಣನಿಕಾ ಜನ್ಮ ಜಲಧೌ ನಿಮಗ್ನಾನಾಂ ದಂಷ್ಟ ಮುರರಿಪು ವರಾಹಸ್ಯ ಭವತಿ ತ್ವದನ್ಯಕ ಪಾಣಿಭ್ಯಾಂ ಅಭಯ ವರದೋ ದೇವತ ಗಣಕ ತ್ವಮೇಕಾ ನೈವಾಸಿ ಪ್ರಕಟಿತ ವರಭೇದ್ಯಭಿನಯ ಭಯಾತ್ರಾತುಂ ದಾತುಂ ಫಲಮಪಿ ಚ ವಾಂಛಾ ಸಮಧಿಕಂ ಶರಣ್ಯೇ ಲೋಕಾನಾಂ ತವ ಹಿ ಚರಣಾವೇವ ನಿಪುಣೌ ಹರಿಸ್ತ್ವಾಂ ಆರಾಧ್ಯ ಪ್ರಣತ ಜನ ಸೌಭಾಗ್ಯ ಜನನೀ ಪುರರಿಪುಮಿಕ್ಷೋಭಮನಯತ್ ಸ್ಮರೋಪಿ ತ್ವಾಂ ನತ್ವಾ ಪ್ರತಿನಯನ ಲೇಖ್ಯೇನ ವಪುಷಾ ಮುನೀನಾಮಪ್ಯಂತಃ ಪ್ರಭವತಿ ಕಿಮೋಹಾಯ ಮಹತಾ ಧನುಃ ಪೌಷ್ಪಂ ಮೌರ್ವೀ ಮಧುಕರಮಯೀ ಪಂಚವಿಶಿಖಾಃ ವಸಂತ ಸಾಮಂ ತೋ ಮಲಯ ಮರುದಾಯೋಥ ನರತಃ ತಥಾಪ್ಯೇಕ ಸರ್ವಂ ಹಿಮಗಿರಿಸುತೇ ಕಾಮಪಿ ಕೃಪಾ ಅಪಾಗತೆ ಲಭ್ವಾ ಜಗದಿತಮನಂಗೋ ವಿಜಯತೆ ಕ್ವನತ್ಕಾಂಚಿತಾಮ ಕರಿಕಲಭಕುಂಭಸ್ತನನತಾಯ ಪರಿಕ್ಷೀನಾಮಧ್ಯೇ ಪರಿಣತ ಶರಚಂದ್ರವದನ ಧನುರ್ಬಾಣಾನ್ ಪಾಶಂ ಶ್ರೇಣಿಮಪಿ ದಧಾನಾಕರತಲೈಃ ಪುರಸ್ತಾದಾಸ್ತಾನಕ ಪುರಮತಿ ದುರಾಹೋ ಪುರುಷಿಕಾಯ ಸುಥಾಸಿಂಥೋರ್ಮಧ್ಯೆ ಸುರವಿಟಪಿ ವಾಟಿ ಪರಿವೃತೆ ಮಣಿದ್ವೀಪೆ ನೀಪೋ ಪವನವತಿ ಚಿಂತಾ ಮಣಿಗೃಹೇ ಶಿವಕಾರೇ ಮಂಜೆ ಪರಮ ಶಿವ ಪರ್ಯಂಕ ನಿಲಯ ಭಜ
भजन्ति त्वां कन्याः कतिचन चिदानन्द लहरी मही मूलाधारे कमपि मणिपूरे कुतवहं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथं सहस्रारे पद्मे सहरहसि पत्या विहरसे सुधाधारसारैः चरणयुगलादर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं भुजगनिपमद्युष्टवलयम् स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुकरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिशम्भो नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशद् वसुदलकलाश्रत्रिवलया त्रिरेखाभिः सार्धं तव चरणकोणाः परिणताः त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकौत्सुक्यादे अमरललनायान्ति मनसा तपोभिर्दुष्प्रापामपि गिरीश सायुजपदवी नरं वर्षीयांसं नयनविरसं नर्मसुजगं तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणीबन्धाः कुचकलशविस्रस्तसिचया हठात्त्रुट्य काञ्चो विगलिततुकूल युवतयः क्षितौ षट् पञ्चाशद् द्विसमधिकपञ्चाशदुदके हुताशे द्वाषष्टिश्चतुरधिक पञ्चाशदनिले दिवि द्विषत्रिंशन् मनसि च चतुष्षष्टिरिति ये मयोघस्तेषामप्युपरि तव पादाम्बुजयुगम् शरज्योत्स्नाशुद्धां शशियुतजटाचूडमकुटां वरत्रासत्राण स्फटिकघटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सदा सन्निदधते मधुक्षीरद्राक्षा मधुरि मधुरीना पणितयः कवीन्द्राणां चेतः कमलवनमालतपरुचिं भजन्ते सन्तः कतिचिदरुणामेव भवति विरिञ्चिः प्रेयस्याः तरुणतरशृङ्गारयगिरिः गभीराभिर्वाग्भिः विदधति सदा रञ्जनममी
सवित्रीभिर्वाचाम् शशिमणिशिलाभङ्गरुचिभिः पशिन्याद्याभिस्त्वाम् सहचरणे सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वा देवी मदनकमलामोद मधुरैः तनुच्छायाभिस्ते तरुणतरणी श्रीसरणिभिः दिवं सर्वामुर्वीं अरुणिमणिमग्ना स्मरति यः भवन्त्यस्य त्रस्य द्वनहरिणशालीननयनाः सहोर्वश्यावश्याः कति कति न के गीर्वाण गणिकाः मुखं बिन्दुं कृत्वा कुचयुगम् अथस्तस्य तदथो हरार्थं ध्यायेद्यो हरमहिषिते मन्मथकला स सद्यः संक्षोभं नयति वनिता इत्यतिलको त्रिलोकीमप्याशु भ्रमयति रवीन्दुस्तनयुगा किरन्ति मङ्गेभ्यः किरणनि कुरुम्बामृतरसं हृदि त्वामाधत्ते किमकरशिलामूर्तिमिव यः स सर्पाणां दर्पं शमयति शकुन्ताधिपैव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया तटिल्लेखा तन्वीं तपनशशिवैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलानां तव कलां महापद्माढव्यां नदीतमलमायेन मनसा महान्तः पश्यन्तो दधति परमाह्लादलकरी भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै निशसि निजसायुज्य पदवी मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपद त्वया हृत्वा वामं वपुः अपरितृप्तेन मनसा शरीरार्थं शम्भोः अपरमपि शङ्के कृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानं ब्रं कुटिलशशिचूडालमकुटं जगत्सूते धाता हरिरवति रुद्रक्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीश स्थिरयति सदा पूर्व सर्वं तदिदमनुगृह्णाति च शिव तवाज्ञामालम्ब्य क्षणचलितयो ब्रूदतिकयो त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे
सीता हेते शश्वन् मुकुलित करोत्तम स मकुटाक विरिञ्चि हि पञ्चत्वं व्रजति हरिराप्नोति विगतिं विनाशं केनाशो भजति धनदो यादि निधनं वितन्द्री माहेन्द्री विततिरपि सम्मेलित दृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पः शिल्पं सकलमपि मुद्रा विरचना गति प्रादक्षिण्य क्रमणमशनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृश सपर्यापर्यायस्तव भवतु यन्मे विलसितम् सुतामप्यास्वाद्य प्रतिभयजरा मृत्युहरिणीं विपद्यन्ते विश्वे विधिशतमखाद्यादिविशदः करालं यक्ष्वेलं कबलितवद कालकलना नशम्भोस्तन्मूलं तव जननिताडङ्गमहिमा किरीटं वैरिञ्चं परिहरपुरः कैडपविदः कठोरे कोटीरे स्खलसि जहिजं भारि मकुटं प्रणम्रेष्वेतेषु प्रसपमुपया तस्य भवनं भवस्याभ्युत्थाने तव परिजनोऽसि विजयते स्वदेहोद्भूताभिः हृणिभिरणिमाद्याभिरपितो निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयनसमृद्धिं प्रणयतो महासंवर्ताग्निः विरचयति नीराजनविधिम् चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनम् स्थितस्तत्तत्सिद्धिः प्रसवपरतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धाद् अखिल पुरुषार्थैककटनाय स्वतन्त्रं ते तन्त्रं क्षितितलमवादेतरदितम् शिवशक्तिः कामः क्षितिरधरविशीतकिरणः स्मरोऽहं स चक्रः तदनु च परामारहरयः अमीप्रल्लेखाभिः तिश्रिभिः अवसानेषु घटिता भजन्ते वर्णास्ते तव जननि नामावयवता स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनो निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्ष वलयाः शिवाग्नौ जुह्वन्तः सुरभिकृतधाराकुतिशते शरीरं त्वं शम्भुः शशिनिहिरवक्षोरुहयुगं तवात्मानं मन्ये
భగవతి నవాత్మానమనఘం. అత శేష శేషీత్యయం ఉభయ సాధారణతయా తిత సంబంధో వా సమరస పరానంద పరయో. మనస్త్వం వ్యోమత్వం మరుదసి మరుత్సారతిరసి త్వమాపత్వం భూమిః త్వయి పరిణతాయాం నహి పరం. త్వమేవ స్వాత్మానం పరిణమయితుం విశ్వవపుష చిదానందాకారం శివయువతి భావేన విప్రేషే. తవాజ్ఞాచక్రస్థం తపన శశికోటిద్యుతిధరం పరం శంభుం వందే పరిమిళిత పార్శ్వం పరచిత. యమారాధ్యం భక్త్యా రవిశ శిశుచీనామ విషయే నిరాలోకే లోకే నివసతి హి పాలోక భువనే. విశుద్ధౌ తే శుద్ధ స్ఫటిక విశదం వ్యోమజనకం శివం సేవే దేవీమపి శివ సమాన వ్యవసిత. యయోకాంత్యాయాంత్యాః శశికిరణ సారూప్య సరణే మిథూతాంతధ్వాంత విలసతి చ కోరీవ జగతి. సమున్మీలత్ సంవిత్ కమల మకరందైకరసికం భజేహం సద్వంద్వం కిమపి మహతాం మానసచరం. యదాలాపాదష్టాదశ గుణిత విద్యా పరిణతిః యదా దత్తే దోషాః గుణమఖిలమద్య పయైవ. తవ స్వాధిష్టానే ఉదవకమధిష్టాయ నిరతం తమీరే సంవర్తం జనని మహతీం తాం చ సమయాం. యదా లోకే లోకాన్ దహతి మహసి క్రోధ కలితే దయాద్రాయా దృష్టిః శిశిరముపచారం రచయతి. తడిత్వందం శక్త్యా తిమిర పరిపంథి స్ఫురణయా స్ఫురన్నానారత్నాభరణ పరిణతేంద్రధనుషం. తవ శ్యామం మేఘం కమపి మణిపూరైక శరణం నిషేవే వర్షంతం హరమిహిరతప్తం త్రిభువనం. తవాధారే మూలే సహసమయయాలాస్య పరయా నవాత్మానం మన్యే నవరసమహాతాండవనగం. ఉభాభ్యామేతాభ్యాం ఉదయ విధిముద్దిశ్య దయయా సనాథాభ్యాం జజ్ఞే జనక జననీ మత్ జగతితం. శివశక్త్యాయుక్తో యది భవతి శక్తః ప్రభవితుం న చేదేహం దేవో న ఖలు కుశలః స్పందితుమపి. అతస్త్వామారాధ్యాం హరిహర విరించాదిభిరపి ప్రణంతుం స్తోతుం మా కథమ కృత పుణ్యః ప్రభవతి. Now we have concluded with the 41 slokas.
of Soundarya Lahari. I would like to thank Nirmalaya for accompanying me on Mridangam. And thank you very much, ABBS and Sri Vishwashanathan, for giving me an opportunity to participate in this great event. Also, I would like to thank my husband, Ramu, for setting up the Zoom for me. Thank you.